अस्तु। सर्वेभ्यः नमो नमः। संस्कृतसम्भाषणकक्षायां सर्वेषां हार्दं स्वागतम्। सरस्वती वन्दना। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहाम्। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिं प्रदां शारदां बुद्धिप्रदां शारदाम्। अस्तु। गतकक्षायां वयं किं किं पठितवन्तः स्मरन्ति वा? लोट् लकार लोट् लकारस्य प्रयोगं वयं पठितवन्तः। यथा पठतु, लिखतु, खादतु, हसतु, वदतु। लोट् लकारः कस्मिन् अर्थे प्रयोगः भवति? आदेशर्थे आदेशार्थे, अनुरोधार्थे, अनन्तरं निमन्त्रणार्थे, आमन्त्रणार्थे, हम्म, लोट् लकारस्य प्रयोगः भवति। तत्र पश्यन्तु, यदा भवान् गच्छतु वा भवती गच्छतु, भवती आगच्छतु, भवती पठतु, भवती लिखतु, एवं किं स्मरन्ति खलु? महोदय। इदानीं एकनिमेषः। एकनिमेषः, अहं किञ्चित् काचित् समस्या अभवत्। हा, श्रूयते? आं महोदय। तु भवन्तः अपि एवम् आदेशं कुर्वन्ति वा? यथा अ, लोट् लकारस्य प्रयोगं कुर्वन्ति वा? वदन्तु। भवान् पठतु। हा, अहं पठामि। अहं पठामि। भवान् लिखतु। हा, अहं लिखामि। भवान् खादतु। हा, अहं खादामि। भवान् पिबतु। अहम् अहं गच्छामि। अहं पिबामि। हा, अहं पिबामि। भवान् हसतु। हा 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 हा, अहं हसामि। इतोपि भवान् शयनं करोतु। अहं शयनं करोमि। हा, अहं शयनं करोमि। अस्तु, इतोपि? भवान् रन्धनं करोतु। ओ, अहं रन्धनं करोमि। हा, रन्धनं करोमि। हम्म, रन्धनम् अभवत्। रन्धनं। भवान् भवान् गृहस्वच्छतां करोतु। अहं गृहस्वच्छतां करोमि। अहं
हा गृहस्वच्छतां करोमि। हा अनन्तरं भवान् अङ्कनं करोतु। अहम् अङ्कनं करोमि। कस्य अङ्कनं करोमि? भवत्याः अङ्कनं करोमि वा? अहं शिल्पी नास्मि। अहं सम्यक् अङ्कनं न करोमि। अस्तु, चिन्ता नास्ति। इतोपि वदन्तु। भवान् गायतु। अहं गायामि। किं गीतं गायामि? स्मरामि। भुवनमण्डले नवयुगमुदयतु सदा विवेकानन्दमयम् सुविवेकमयं स्वानन्दमयम् तमोमयं जनजीवनमधुना निष्क्रियतालस्याग्रस्तं रजोमयमिदं किं वा बहुधा क्रोधलोभमोहमिहतं भक्तिज्ञानकर्मविज्ञाने भवतु सात्विकोतोत्तमयम् सदा विवेकानन्दमयं सुविवेकमयं स्वानन्दमयम्। अस्तु, वदतु। इतोपि अहं किं किं करोमि वदतु, आदेशं कुर्वन्तु। भवान् भवान् फलरसं पिबतु। किं? भवान् फलरसं पिबतु। मम समीपे फलरसं नास्ति। भवती फलरसं ददातु। अस्तु, इतोपि इदानीं पश्यन्तु, वयं यदा अनुमतिं स्वीकुर्मः, अनुमतिं वयं किं वदामः? न उत्तमपुरुषे एकवचने यथा अहं पठामि, भवती पठतु। अहं लिखामि, एवं वदन्ति वा? अहं खादामि इत्युक्ते अहम् अनुमतिं स्वीकरोमि इति। अहं खादामि, अहं पश्यामि, अहं गच्छामि, अहम् आगच्छामि, वदन्ति वा? अहं जलं पिबामि। जलं पिबतु। धन्यवादः। इ- अहं दूरदर्शनं पश्यामि। पश्यामि न पश्यामि, आं पश्यतु। अहं कक्षे प्रविशामि। अहं कक्षायां वा कक्षां प्रविशामि, आं प्रविशतु। अहं क्रीडामि। क्रीडतु, भवती क्रीडतु। अहं फलं खादामि। खादतु। अहम् अटामि। किं? पुनः वदतु। अहम् अटामि। अटानि। यदि अटानि भवति, आम् अटतु। इतोपि अस्तु, इदानीं भवन्तः जुस्मत् शब्दे प्रयोगं कुर्वन्ति वा? यथा आ, कः वीडियो आन् करोति? भवतीषु वा भवत्सु कापि वा कोऽपि वीडियो आन् करोतु इति। तर्हि सर्वे भवन्तं भवतीं निवेदयन्ति, वदन्ति, आदेशं कुर्वन्ति सर्वे। शीघ्रं करोतु। भवतीषु वा भवत्सु व्रतति। इदानीं व्रततिं सर्वे वदन्तु। त्वं पठ, त्वं पठ व्रतति।
हाँ বললেন স্যার? त्वं पठ মানে আমি পড়বো। त्वं पठ इत्युक्ते जुष्मत् शब्दस्य प्रयोगः त्वं पठ त्वं लिख त्वं खाद त्वं पश्य त्वं चल त्वं गच्छ त्वं उत्तिष्ठ त्वं उपविश एवं वयं सर्वे ब्रततिं आदेशं कुर्मः कुर्वन्ति वा एकैकम् अहं खाता सॉरी सर्वे कुर्वन्ति भवति त्वं पठ हाँ पठ अहं त्वं पठ पिब अहं पिबोति अहं पिबामि पिबामि सॉरी त्वं लिख अहं लिखामि त्वं खाद अहं खादामि त्वं वद त्वं संस्कृतं वद गच्छति खादति अस्तु वदतु अहं संस्कृतं वदामि त्वं हस हा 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 अनन्तरं त्वं पच पोचो मीन्स पच मीन्स पचा पच मीन्स पचति ओ पचति रन्धनं कुर्वन्ति रन्धनं करोमि त्वं चमसा दद चमसं दद चमसं दद ददामि दद हाँ हम चमसं ददामि एवं वदतु अस्तु साधु एवं वयं जुष्मत् शब्दस्य प्रयोगं कुर्मः त्वं पठ तं लिख तं खाद तं चल तं वद तं आगच्छ तं उपविश तं उत्तिष्ठ तं पश्य तं वाक्यं वद त्वं संस्कृतं वाक्यं वद मेघदीपा त्वं वाक्यं वद मेघदीपे त्वं वाक्यं वद स्पष्टम् एवं वयं संबोधनं कृत्वा वयं वक्तुं शक्नुमः यथा सुमना सुमने यथा मेघदीपा मेघदीपे अनिन्दिता अनिन्दिते प्रतीकः प्रतीक राजकुमारः राजकुमार एवं सम्बोधनं वयं सम्बोधनं कृत्वा वक्तुं शक्नुमः अस्तु यथा इतोपि कापि वीडियो ऑन करोतु महोदय आम् युवं प्रयोग कृत्वा किञ्चित् वाक्य वदतु अस्तु युवां वक्तुं शक्नुवन्ति चिन्तयतु जनद्वयं वीडियो ऑन करोतु वदामि इतोपि व्रतति अस्ति अनन्तरम् अनन्दिता अस्ति युवां सर्वे वदन्तु भवत्यौ अभिनयं कुरुताम् अस्तु युवां पुस्तकं पठतम् युवां पुस्तकं पठतम् उत्तरं किं भवति आवां पुस्तकं पठावः एवं सर्वे वदन्तु द्वौ अभिनयं करिष्यतः यथा युवां लिखतम् लिखतम् युवां लिखतम् युवां खादतम् युवां पठतम् युवां पिबतम् उत्तमम् एवं भास्वती मेघदीपा प्रतीक धीति सुमने पाम्मि वाक्यानि वदन्तु आदेशं कुर्वन्तु द्विवचने युवं हसतम् युवाम् उत्तिष्ठत वदतु आवां न उत्तिष्ठावः
भवत्याः आदेशं न पालयावः। ध्रुवं गायतम् न श्रूयते। अनन्तरं वाक्यं युवं क्रीडतम् इतोपि युवं चलच्चित्रं पश्यतम् चलच्चित्रं पश्यतम्। युवम् अन्म्यूट् करोतम् अनम्यूट् कुरुतम्। क्षम्यतां। unmute धन्यवादः। साधु, उत्तमः प्रयोगः। किमस्ति? युवाम् अन्म्यूट् कुरुतम्। इतोपि धन्यवादः। अन्ये वदन्तु, आदेशं कुर्वन्तु। ध्रुवं युवं दन्तधावनं करोतु दन्तधावनं कुरुतम्। कुरुतम् अस्तु अधुना दन्तधावनस्य समयो नास्ति। रात्रिकालीन युवं रात्रिकालीन भोजनं कुरुतम् किञ्चित् अनन्तरं किञ्चित् अनन्तरं करिष्यावः। किञ्चित् अनन्तरं करिष्याव। अस्तु, इदानीं पश्यन्तु, पाम्मि भवती करोतु। इदानीं पश्यन्तु, बहुवचने वयम् अभ्यासं कुर्मः। यथा त्वं, युवां, यूयं पुस्तकं पठत। वयं पुस्तकं पठामः। सर्वे वदन्तु। यूयं कवितां लिखत। वयं कवितां लिखामः। एवं भवन्तः अन्ये ये सन्ति, भवन्तः भवत्याः प्रश्नम् आदेशं कुर्वन्तु। यूयं वार्तालापं कुरुत यूयं वार्तालापं कुरुत। अस्तु, सम्यक्। वार्तालाप वयं वार्तालापं न करोमि। न कुर्मः। सम्यक्। इतोपि यूयं पानीपुरीं खादत खादत। वयं पानीपुरीं ददतु। त्वं पानीपुरीं दद वा त्वं पानीपुरीम् आनय। त्वं पानीपुरीम् आनय। अहं पानीपुरीम् आनयामि यूयं स्वीकुरुत यूयं स्वीकुरुत। कुर्मः। अनन्तरं यूयं पुस्तकं पठत यूयं पुस्तकं पठत। वयं पुस्तकं पठामः। उत्तमं। भास्वती, त्वं वद, त्वं वाक्यं वद, त्वम् आदेशं कुरु। भास्वती नास्ति वा? भास्वती निद्राति किम्? हरि ओम्। अन्तर्जाले समस्या भवति। सत्यं। भवती लेफ्ट् भवतु, पुनः जायिन् करोतु। अनन्तरं तर्हि सम्यक् वयं किञ्चित् एवम् अभ्यासं कुर्मः। अभ्यासस्य आवश्यकता अस्ति। पुनश्च वयं क्रियापदं पठामः। यथा सः पठतु, तौ पठतां, ते पठन्तु, त्वं पठ, युवां पठतं,
यूयं पठत, अहं पठामि, आवां पठाव, वयं पठाम। एवं किञ्चित् अभ्यासं कुर्मः क्रियापदानां, तदा वयं वाक्यानि वक्तुं शक्नुमः, आदेशं कर्तुं शक्नुमः। अस्तु अस्तु, आं अद्य महोदय। अद्य किञ्चित् भिन्नं किञ्चित् पठामः। पुनश्च वयं संबोधनमपि पठितवन्तः। यथा पुंलिङ्गे ये अकारान्तशब्दाः सन्ति, राजकुमारः, प्रतीकः, रामः, लक्ष्मणः, अर्जुनः, कृष्णः, भीमः, श्यामः, गोपालः, एवं ये शब्दाः सन्ति, वयं यदा सम्बोधनं कुर्मः तदा वयं कथम् आह्वानं कुर्मः? न प्रतीक, त्वम् आगच्छ, प्रतीक, त्वं पठ, प्रतीक, त्वं लिख, एवं वयं कर्तुं शक्नुमः। स्त्रीलिङ्गे आकारान्त स्त्रीलिङ्गे वयं कथं वदामः? यथा रमा, किं भवति? रमे, किं सत्यं? रमे, आगच्छ, अनिन्दिते, लिख, मेघदीपे, पठ, सुमने, उपविश, एवं सम्यक्। तु आकरन्त स्त्रीलिंग शब्दे शब्दस्य रमा रमे, अनिन्दिता अनिन्दिते, सुमना सुमने, शीता शीते, राधा राधे, वयं वदामः खलु राधे राधे वदामः सम्बोधनम्। अस्तु, तो एवं कुर्मः। पुनश्च ईकारान्त ये स्त्रीलिङ्गशब्दाः सन्ति, यथा गौरी, अनन्तरं किं किम् अस्ति? न सरस्वती, पार्वती, तत्र ई दीर्घ अस्ति, ह्रस्व भवति, पार्वती, गौरी, सरस्वती, एवं हे सरस्वती, तखन हे सरस्वती न, हे सरस्वती, हे गौरी, हे पार्वती, एवं यत्र इत्युक्ते ईकारान्त स्त्रीलिङ्गशब्दाः सन्ति, तत्र ईकारः भवति, छोटा ई। अनन्तरं फलं फल, पुष्पं पुष्प, मित्रं मित्र, तत्र अकारान्त स्त्री नपुंसकलिङ्गशब्दे पुंलिङ्ग नपुंसकलिङ्ग उभयत्र समानं भवति। अस्तु, तो एवं वयं किञ्चित् व्यवहारं कुर्मः वा? यथा अनिन्दिते, पुस्तकं पठ, सुमने, वाक्यं लिख, एवं मेघदीपे, वाक्यं वद, एवं वाक्यानि वदामः वा? व्रतति अस्ति, व्रतति, व्रतति, उत्तिष्ठ, एतत् त्वम् उत्तिष्ठ, एवम् आगच्छति। तो वयं सम्बोधनं कुर्मः वा? कुर्वन्तु, परस्परं सम्बोधनं कुर्वन्तु, वाक्यं वदन्तु। हरि ओम्, श्रूयते? आं महोदय। प्रतीकः त्वं लिख। न, प्रतीकः न, प्रतीक, प्रतीक तं लिख। त्वं लिख, उत्तमम्। इतोपि अन्ये अपि वदन्ति वा? यूयं वदत। अनिन्दिते अग्रजे त्वं पठ। उत्तमम्। अनन्तरं मेघदीपे त्वं वद। मेघदीपे त्वं वाक्यं वद। सुमने तं खाद। दीप्ति त्वं चोकोलेहं दद। मम्मी अग्रजे तं हस।
उत्तमम्। इतोपि प्रतीक अनम्यूट कृत्वा वद। सम्यक्। अस्तु। सुमने त्वं गीतं कुरु। त्वं गीतं कुरु। अस्तु, उत्तमम्। अनन्तरं वयं पठामः। वयम् एवं भवन्तः सम्भाषणकाले एवं भवन्तः व्यवहारं भवत्या सुमने वद। सुमने त्वं किं गच्छ। अस्तु, तो सम्भाषणकाले वयं एवं प्रयोगं कुर्मः। इदानीं पश्यन्तु, अहम् एकं चित्रं दर्शयामि। कस्य चित्रं भवन्तः वदन्तु। अस्तु, आं महोदय। हम्म, एकनिमेषः। हरि ओम्। दृश्यते वा? दृश्यते? आं महोदय। महोदय। किमस्ति? वृक्षः। वृक्षः। वृक्षः अस्ति। कः अस्ति? वृक्षः। अस्ति। वृक्षः अस्ति। वृक्षः पूर्वं, वृक्षः पूर्वं पादपः इत्युक्ते प्लांट्स्, लघु पादपः आसीत्। पादपः आसीत्। वृक्षः अस्ति। वृक्षः पूर्वं पादपः आसीत्। पादपः पूर्वं अंकुरः आसीत्। कः आसीत्? न अंकुरः आसीत्। अंकुरः पूर्वं बीजम् आसीत्। अंकुरः पूर्वं बीजम् आसीत्। एवं आसीत् इत्युक्ते भूतकाले। यथा प्रतीक, प्रतीकः पूर्वं शिशुः, शिशुः आसीत्। प्रतीकः पूर्वं शिशुः आसीत्। प्रतीकः युवकः अस्ति। प्रतीकः पूर्वं बालकः आसीत्। बालकः आसीत्। बालः आसीत्। मेघदीपा पूर्वं शिशुः आसीत्। बाला आसीत्। किं सत्यं? मनमोहन सिंह पूर्वं प्रधानमंत्री आसीत्। प्रधानमंत्री आसीत्। बुद्धदेव भट्टाचार्य कः आसीत्? न पश्चिम बंगस्य मुख्यमंत्री आसीत्। एवं आसीत्। विराट कोहली महोदयः क्रिकेट दलस्य, भारतीय क्रिकेट दलस्य कः आसीत्? अधिनायकः आसीत्। एवं आसीत्।
द्वारा वाक्यानि वदन्ति वा? कः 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 आसीत्? वदन्तु। पाटना पूर्वे ताम्रलिप्तम् आसीत्। पाटना पूर्वं ताम्रलिप्तम् आसीत्। इतोपि वदन्तु। कलिकाता भारतवर्षस्य राजधानी आसीत् पूर्वं। वदन्तु। आसीत्। धनिकः पूर्वं दरिद्रम् आसीत्। दरिद्रः आसीत्। कुक्कुटः कुक्कुटः पूर्वं अण्डः आसीत्। अंडं वा अंडः आसीत्। इतोपि। फलं पूर्वं किम् आसीत्? पुष्पम् बीजम् बीजम् आसीत्। आसीत्। फलं पूर्वं पुष्पम् आसीत्। पुष्पम् आसीत्। पुष्पं पूर्वं किम् आसीत्? पुष्पं पूर्वं कलिका आसीत्। कलिका सः पूर्वं राम आसीत्। प्रतीक वदतु, किं वदति? न श्रुतवान्। हरि ओम प्रतीक। अस्तु, अन्ये वदन्तु, चिन्ता नास्ति। आसीत्। वदन्तु, वाक्यानि चिन्तयन्तु। कः कः आसीत्? कः किम् आसीत्? शिक्षकः पूर्वं कः आसीत्? छात्रः आसीत्। वदामि। छात्र सः आसीत्। छात्रः आसीत्। वृद्धः पूर्वं कः आसीत्? सः युवकः पूर्वं आसीत्। युवकः आसीत्। युवकः पूर्वं कः आसीत्? युवकः किशोरः आसीत्। किशोरः आसीत्। हाँ, बालकः उत्तमं। वाल्मीकिः पूर्वं कः आसीत्? रत्नाकर दस्यु दस्युः आसीत्। कालिदासः पूर्वं कः आसीत्? अति मूर्खः आसीत्। मूर्खः आसीत्। पश्यतु, बहूनि वाक्यानि भवन्ति, भवन्तः न चिन्तयन्ति, न वदन्ति। मम अङ्गुल्यां पूर्वम् अङ्गुलीयकम् आसीत् वा अङ्गुलीयकम् आसीत्। मम ललाटे। हाँ, वदतु पामि। उपनेत्रस्य पूर्वं चक्षुमासीत्। उपनेत्रस्य पूर्वं किम् आसीत्? चक्षु आसीत्। उपनेत्रस्य नेत्रमस्ति। अस्तु, भवतु, चिन्ता नास्ति। किन्तु नेत्रं तु न भवति मनुष्यस्य। मस्तके केशः आसीत्। कस्य? मस्तके केशः आसीत्। केशः आसीत्। अन्नस्य पूर्वं तण्डुलम् आसीत्। अन्यं पूर्वं तण्डुलम् आसीत्। अन्नं पूर्वं तण्डुलम् आसीत्। तण्डुलं पूर्वं धान्यम् आसीत्। धान्यं पूर्वं वृक्षम् आसीत्। धान्यवृक्षः आसीत्। इतोपि धान्यमिति पूर्वं सस्यम् आसीत्। धान्यं वृक्षः सम्यक् नास्ति, सस्यं सम्यक् अस्ति। भवनं पूर्वं कुटीरम् आसीत्। भवनं पूर्वं कुटीरम् आसीत्। अस्तु, कुटीरम् आसीत्। मार्गं पूर्वम् अरण्यम् आसीत्। मार्गः पूर्वम् अरण्यम् आसीत्। उत्तमं। नगरः पूर्वं ग्रामम् आसीत्। नगरं पूर्वं ग्रामः आसीत्।
उत्तमं साधु उत्तमं साधु अनन्तरं पश्यन्तु अहं युवकः अस्मि अहं पूर्वं शिशुः शिशुः आसम् अहं पूर्वं शिशुः आसम् अहं पूर्वं स्थूलः आसम् अहं पूर्वं स्थूलः आसम् अहं पूर्वं पश्चिमबङ्गे आसम् अहं पूर्वं पश्चिमबङ्गे आसम् अहं सम्प्रति अधुना वाराणस्याम् अस्मि अहं पूर्वं पश्चिमबङ्गे आसम् आसम् अहम् आसम् अहं पूर्वं चतुरः आसम् एवं भवन्तः अपि वाक्यानि वक्तुं शक्नुवन्ति भवन्तः पूर्वं किम् आसन् वदन्ति वा अहं पूर्वं सरलम् आसन् सरला सरला आसन् उत्तमम् अहं पूर्वं अ, विद्यालये अ, विद्यालयस्य छात्रा आसीत् आसम् आसम् अहं पूर्वं विद्यालयस्य छात्रः आसम् उत्तमम् वदतु अहं पूर्वं किशोरी आसन् हाँ अहं पूर्वं किशोरी वा बालिका बालिका आसम् उत्तमं सम्यक् इतोपि बृहति मेघदीपे भास्वती किं पम्मि বলদ बोलोत् किं वदति न श्रूयते বলদ বলদ হয় না বোকা ओ बोका इत्युक्ते किं मूर्खः वदति प्रमत्तः प्रमत्तः इत्युक्ते पागोल् प्रमत्तः मूर्खः एवं वदति बोका मूर्खः अहं पूर्वं मूर्खः आसम् मूर्खा आसम् अहं पूर्वं नर्तकी आसन् आसम् मौकारः आसम् इतोपि वदति भवती पूर्वं किम् आसीत् अहं वदतु पूर्वं अधुना गृहिणी अस्मि अहं पूर्वं युवती आसम् अहं पूर्वं युवती आसम् वदन्तु आसम् मेघदीपे भवती पूर्वं किम् आसीत् वा भवती पूर्वं का आसीत् अहं पूर्वं गायिका आसम् अहं पूर्वं गायिका आसम् उत्तमम् इतोपि तर्हि आसम् अहम् आसम् सः आसीत् स्पष्टम् अनन्तरं पश्यन्तु एकवारं वयं पुस्तकानि पश्यामः अस्तु इतोपि सरलं भविष्यति दृश्यते वा पश्यन्तु दृश्यते आम् बुद्धः पूर्वं राजकुमारः आसीत् बुद्धः पूर्वं राजकुमारः आसीत् वृद्धः पूर्वं युवकः आसीत् वृद्धः पूर्वं कः आसीत्
विद्यः पूर्वं युवकः आसीत् वृक्षः वृक्षः पूर्वम् अंकुरः आसीत्। एवं अद्य 23 दिनाङ्कः गुरुवासरः च अस्ति। ह्यः 22 दिनाङ्कः बुधवासरः च आसीत्। ह्यः कः वासरः आसीत्? यः तु गुरुवासरः अद्य शुक्रवासरः अद्य शुक्रवासरः अस्ति। ह्यः गुरुवासरः आसीत्। अद्य कः दिनाङ्कः? अद्य नवमदिनाङ्कः नवमदिनाङ्कः अस्ति। फेब्रुवरि ह्यः मासस्य 8मदिनाङ्कः आसीत्। आसीत् स्पष्टं पश्यन्तु। आसीत्। अद्य रविवासरः अस्ति। ह्यः शनिवासरः आसीत्। अद्य शनिवासरः अस्ति। अद्य शुक्रवासरः आसीत्। एवमस्ति। अद्य शुक्रवासरः अस्ति। ह्यः कः वासरः आसीत्? यः गुरुवासरः अद्य गुरुवासरः अस्ति। ह्यः कः वासरः आसीत्? यः बुधवासरः आसीत् आसीत्। अनन्तरम् अद्य बुधवासरः अस्ति। ह्यः कः वासरः आसीत्? यः मङ्गलवासरः आसीत् अद्य मङ्गलवासरः अस्ति। ह्यः कः वासरः आसीत्? यः सोमवासरः वासरः आसीत् अद्य सोमवासरः अस्ति। ह्यः कः वासरः आसीत्? पश्यन्तु। अंकुरः अधुना वृक्षः अस्ति। अधुना वृक्षः अस्ति। युवकः पूर्वं बालकः आसीत्। अनन्तरम् अनिन्दिते वदतु। वद त्वं वद। वाल्मीकिः वाल्मीकि पूर्वं पूर्वं वैधः आसीत् गङ्गानदी भारतदेशे अस्ति गङ्गानदी भारतदेशे भारतदेशे अस्ति सुभाष चन्द्र बोसः देशभक्तः आसीत् विश्वनाथमन्दिरं वाराणस्याम् अस्ति पुष्पं पूर्वे कलिका आसीत् पूर्वं कलिका आसीत् विवेकानन्दस्य नाम नरेन्द्रः इति अस्ति न आसीत्। बालकः इदानीं तरुणः अस्ति वाराणसी उत्तरप्रदेशे अस्ति सम्यक्। एवं स्पष्टं खलु? अनन्तरं पश्यन्तु। एकवचने पश्यन्तु। वृक्षः अस्ति। अंकुरः आसीत्। अंकुरः आसीत्। अनन्तरं एकैकं पृच्छामि। भास्वती भवती वदतु। वृद्धः अस्ति। न श्रूयते। हेडफोन व्यवहारं करोति वा? हेडफोन यदि व्यवहारं करोति तर्हि त्यजतु। न श्रूयते। मेघदीपे वदतु। वृद्धः अस्ति। वृद्धः अस्ति युवकः आसीत् दरिद्रः अस्ति धनिकः आसीत् पण्डितः अस्ति मन्दः आसीत् शान्तः अस्ति क्रूरः आसीत् कृशः अस्ति स्थूलः आसीत् स्थूलः आसीत्। इदानीं पश्यन्तु द्विवचने आस्ताम्। अधुना स्तः पूर्वम् आस्ताम्। वृद्धौ स्तः बालकौ आस्ताम्। पाम्मि भवती वदतु। धनिकौ स्तः दरिद्रौ आस्ताम् स्थूलौ स्तः कृशौ आस्ताम् क्रूरौ स्तः शान्तौ आस्ताम् दुर्जनौ स्तः सज्जनौ आस्ताम् सुन्दरौ स्तः कुरूपौ आस्ताम् उत्तमं साधु। अनन्तरं पश्यन्तु बहुवचने। श्वेतकेशाः सन्ति। इत्युक्ते श्वेतकेशाः श्वेतकेशधारी इति श्वेतकेशाः सन्ति
कृष्णकेशाः आसन् श्वेतकेशाः सन्ति इत्युक्ते मस्तके श्वेतकेशाः सन्ति पूर्वं किम् आसन् कृष्णकेशाः आसन् बहुवचने अनन्तरं धीति भवती वदतु दन्ताः न सन्ति दन्ताः आसन् फलानि पक्यानि सन्ति फलानि अपक्यानि आसन् नायकाः सन्ति नृपाः आसन् यानानि सन्ति शकटाः आसन् राज्यानि अष्टविंश सन्ति अष्टविंशतिः सन्ति राज्यानि पञ्चविंशतिः आसन् उत्तमं तर्हि एकवचने महोदय पश्यन्तु आं वदतु शकट इत्युक्ते शकटः इत्युक्ते यानम् इत्युक्ते चिन्तयतु यानम् इत्युक्ते यन्त्रम् अस्ति यानानि सन्ति शकटः इत्युक्ते यथा चिन्तयतु अश्वशकटं गोशकटं एवं आं महोदय स्पष्टम् तो एवं आसीत् आस्ताम् आसन् आसीत् आस्ताम् आसन् एकवचने द्विवचने बहुवचने प्रयोगः अस्तु स्पष्टं खलु आं महोदय स्पष्टम् आसीत् आस्ताम् आसन् इदानीं भवन्तः किञ्चित् बहुवचने वाक्यानि वदन्ति वा यथा वृक्षे फलानि आसन् फलानि पूर्वं पुष्पाणि आसन् फलानि पूर्वं पुष्पाणि आसन् वृद्धाः पूर्वं युवकाः आसन् युवकाः पूर्वं बालाः आसन् अस्तु महिलाः इत्युक्ते गृहिण्यः पूर्वं युवत्यः आसन् युवत्यः पूर्वं बालाः आसन् किं स्पष्टं बहुवचने वाक्यानि वदन्ति वा वृक्षौ पूर्वं अंकुरौ आसन् ऐसा मतलब वृक्षौ पूर्वं अंकुरौ आस्ताम् द्विवचने अनन्तरम् इदानीं बहुवचने वाक्यानि वदामः वा वृक्षाः पूर्वम् अंकुराः आसन् पुष्पाणि पूर्वं कलिकाः आसन् वाक्यानि वदन्ति वा बुद्धदेव पूर्वं राजकुमारो आसन् राजकुमारो पूर्वं शिशुः आसन् न मेघदीपे द्विवचन एवं बहुवचने केवलं बहुवचने वदतु इदानीं यथा फलानि पूर्वं पुष्पाणि आसन् पुष्पाणि पूर्वं किम् आसन् कलिकाः आसन् किम् वृक्षाणि पूर्वम् अंकुराणि आसन् न आसन् वृक्षाः वृक्षाः पूर्वम् अंकुराः आसन् उत्तमम् इतोपि वाक्यानि वदन्ति वा वदन्तु इतोपि वाक्यानि बहुवचने मीनाः पूर्वम् अण्डाः आसन् अण्डाः आसन् इतोपि वदन्तु धान्याः पूर्वं सस्याः आसन् सस्यानि धान्यानि पूर्वं सस्यानि आसन् आलुकानि पूर्वम् अङ्गमूलाः आसन् आलुकानि पूर्वं मूलानि आसन् इतोपि अन्ये शुष्कपत्राणि पूर्वं सतेजपत्राणि आसन् शुष्कपर्णानि पूर्वं हरितपर्णानि आसन् हरितपर्णानि आसन् आमाम् वा सजीवपर्णानि आसन्
वृद्धस्य केश इति श्वेतकेशाः पूर्वं कृष्णकेशाः आसन्। मानवाः पूर्वं वानराः आसन्। मानवाः पूर्वं वानराः आसन्। उत्तमम्। विद्यालयाः पूर्वं पाठशालाः आसन्। हाँ, विद्यालयाः पूर्वं शालाः आसन्। उत्तमम्। वाक्यानि चिन्तयन्तु। वयं वाक्यानि चिन्तयामः। अध्यापिकाः पूर्वं छात्राः आसन्। उत्तमम्। पुस्तकानि पूर्वं पुथि आसन्। हाँ, पुस्तकानि पुस्तकानि पूर्वं पूर्वं मातृकाः आसन्। संस्कृते मातृका उच्यते। नदीः पूर्वं जलरेखाः आसन्। किं पुनः वदतु? नदीः पूर्वं जलरेखा आसन्। नद्यः पूर्वं नद्यः जलरेखाः आसन्। जलरेखा नाम মানে নদীটা প্রথমেই তো অতটা মানে বৃহৎ একটা আকার নিতে পারেনি। প্রথমে হয়তো সরুভাবে প্রবাহিত হচ্ছিল। তারপরে সেটা পাড় ভেঙে ভেঙে অনেকটা জায়গা নিয়েছে। अस्तु भवतु। इतोपि इदानीं पर्जन्यानि पूर्वं जलीयबाष्पानि आसन्। अस्तु अस्तु इदानीं वदन्ति वा द्विवचने वाक्यानि वदन्तु। शैशवकाले मम द्वौ दन्तौ आस्ताम्। दन्तौ आस्ताम्। हरि ओम्। अहं चिन्तयामि सर्वेषां द्वौ दन्तौ आस्ताम्। अस्तु सत्यम्। हरि ओम्। मूषकः भवति खलु मूषकः तस्य द्वौ दन्तौ। वदतु वदन्तु द्वौ द्वौ किम् आस्ताम्? मम आ, किं वदामि मम गृहे द्वौ कुक्कुरौ आस्ताम् वा कुक्कुरौ आस्ताम् वा शुनकौ आस्ताम्। मम गृहे द्वौ मार्जारौ आस्ताम्। उत्तमम्। एवं वदन्ति वा वाक्यानि? द्विवचने वाक्यानि वदन्तु। यथा वृद्धौ युवकौ आस्ताम्, युवकौ बालकौ। मम हस्ते द्वौ कङ्कणम् आस्ताम्। कङ्कणे कङ्कणं कङ्कणे कङ्कणानि कङ्कणे आस्ताम्। मम गृहे द्वौ द्विचक्रिके आस्तम्। ओ मम गृहे द्वे द्विचक्रिके इत्युक्ते द्विचक्रिके आस्ताम्। उत्तमम्। अन्ये वदन्ति वा? शीघ्रं शीघ्रं वाक्यानि रचयन्तु। शैशवकाले मम द्वे पुस्तके आस्ताम्। पुस्तके आस्ताम्। केवलं पुस्तके आस्ताम्। उत्तमम्। इतोपि वृक्षौ पूर्वे अङ्कुरौ आस्ताम्। वृक्षौ पूर्वम् अङ्कुरौ आस्ताम्। किं रोचते? वदतु। चिन्तयतु वाक्यं विचिन्त्य वदतु। हरि ओम्। एतत् भवतां कार्यमस्ति। एकवचने 10 वाक्यानि लिखन्तु, द्विवचने 10 वाक्यानि लिखन्तु, बहुवचने 10 वाक्यानि लिखन्तु। अस्तु। श्वः इत्युक्ते श्वः यदि कालांशः भवति सर्वे श्रावयन्तु। अस्तु। एकवचने 10, द्विवचने 10, बहुवचने 10। किं सम्यक्? सम्यक्। किञ्चित् चिन्तयन्तु भवन्तः। बहूनि वाक्यानि भवन्ति। अस्तु।
अनन्तरं पश्यन्तु, वयं किञ्चित् अग्रे पश्यामः। दृश्यते वा? न दृश्यते। एकवारम् अहं स्क्रीन् शेर् करोमि। एतत् वयं पठामः प्रथमपुरुषे, अस्ति स्तः सन्ति आसीत् आस्ताम् आसन् इति। इदानीं पश्यन्तु, अधुना त्वम् असि, पूर्वं त्वम् आसीः, त्वम् आसीः। किं त्वम् आसीः? यथा उदाहरणं पश्यन्तु, त्वं नवमकक्षायाम् असि, त्वं नवमकक्षायाम् असि, त्वम् अष्टमकक्षायाम् आसीः, त्वं चतुरः असि, त्वं मूर्खः आसीः, त्वं प्रवीणः असि, त्वं मन्दः आसीः, त्वं कृशः असि, त्वं स्थूलः आसीः, त्वं भारते असि, त्वं विदेशे आसीः। किं स्पष्टम्? एकवारम् अहं वदामि। महोदय। अनिन्दिते युवती, त्वं युवती असि, त्वं पूर्वं शिशुः आसीः, त्वं पूर्वं शिशुः आसीः। ब्रतति, त्वं पूर्वं युवती आसीः। पाम्मि, त्वं पूर्वं विद्यालयस्य छात्रा आसीः। किं स्पष्टम्? एवं त्वम् असीः इत्युक्ते त्वं तम् असि, त्वम् आसीः। यथा अहं शिशुः आसम्, अहं पूर्वं किम् आसम्? त्वं पूर्वं बालकः असीः। बालकः आसीः। अहं पूर्वं चतुरः आसम्, अहं पूर्वं कः आसम्? त्वं पूर्वं चतुरः असि। आसीः। अस्तु, अहं पूर्वं विद्यालयस्य छात्रः आसम्, अहं पूर्वं विद्यालयस्य छात्रः आसम्। ब्रतति, अहं पूर्वं कः आसम्? ब्रतति? হ্যাঁ স্যার, কি বললেন? আমি শুনতে अहं पूर्वं विद्यालयस्य छात्रः आसम्, अहं पूर्वं कः आसम्? अहं पूर्वं अहं पूर्वं कः आसम्? বুঝতে পারছি না। अस्तु, मेघदीपे, अहं पूर्वं कः आसम्? त्वं पूर्वं विद्यालयस्य आसीः। छात्रः छात्रः आसीः। आसीः। ब्रतति, त्वम् आसीः, अहम् आसम्। त्वं विद्यालयस्य छात्रा आसीः, अहं विद्यालयस्य ছাত্রः आसम्। যখন আমি এরকম জিজ্ঞাসা করছি যে আমি বিদ্যালয়ের ছাত্র ছিলাম, আমি কে ছিলাম, তখন তোমার উত্তরটা কি হবে? যে হ্যাঁ, তুমি বিদ্যালয়ের ছাত্র ছিলে, তাই না? তো অহমের জায়গায় ত্বম আসবে। ত্বম বিদ্যালয়स्य ছাত্রः आसीः। इदानीं वदतु, अहं बालः आसम्, अहं कः आसम्? त्वं पूर्वे बालः आसम्। आसीः। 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 अहं पूर्वं अहं पूर्वं शान्तः, अहं पूर्वं शान्तः आसम्। त्वं पूर्वे शान्तः आसीः। त्वं पूर्वं शान्तः आसीः। अहं पूर्वं चतुरः आसम्। त्वं पूर्वे चतुरः आसीः। अहं पूर्वं मूर्खः आसम्। त्वं पूर्वे मूर्खः आसीः। अहं पूर्वं शिशुः आसम्। त्वं पूर्वे शिशुः आसीः। अहं पूर्वं विद्यालयस्य छात्रः आसम्। त्वं पूर्वे विद्यालयछात्रः आसीः। अहं पूर्वं दरिद्रः आसम्।
त्वं पूर्वे दरिद्रः आसि अहं पूर्वं भिक्षुकः आसम्। त्वं पूर्वे भिक्षुकः आसि अस्तु, हा, सम्यक्। इदानीं वदन्तु, अहं पूर्वं कः कः आसम्? वदन्तु सर्वे एकमेकं वाक्यं। त्वं पूर्वे विद्यालयस्य छात्राः आसीः। हा, पूर्वे न, पूर्वं। पूर्वं त्वं उत्तमं। पूर्वं गायकम् आसि गायकः आसीः। गायकः आसि हा, त्वं पूर्वम् आरक्षकः आसि आसीः, आरक्षकः आसीः। अस्तु, वदन्तु। तं पूर्वं कर्मकारः आसीः अस्तु अस्तु, अहं न जानामि, भवती जानाति। अहं तु आसम्। हा, त्वं अनन्तरं? पूर्वं शान्तः आसीः हा, उत्तमं। मेघदीपे धीति भास्वती प्रतीक अस्ति वा? प्रतीक गतवान्। नास्ति त्वं पूर्वं चित्रकारः आसिः अस्तु, त्वं पूर्वं इदानीं गायकः आसीः अस्तु, त्वं पूर्वं वादकः आसीः हम्म। मेघदीपे त्वं भास्वती न वदतु। त्वं वदतु वदतु। पूर्वे त्वं छात्रः आसिः अहं पूर्वं छात्रः आसम्। सत्यम्, अधुना अपि छात्रः अस्मि। त्वं पूर्वम् अभियन्ता आसीः। ओ, अभियन्ता आसम्। अस्तु, अहं पूर्वं मूर्खः आसम्। वयं सर्वे अपि मूर्खः आसन् आसम् न, आस्म। आस्म अस्तु, तत् स्पष्टं खलु? त्वम् आसीः, त्वम् आसीः। इदानीं पश्यन्तु, अनिन्दिता वर्तते। अस्तु, युवां, युवां पूर्वं बाले आस्तम्। युवां पूर्वं बाले आस्तम्। किं सम्यक्? युवां पूर्वे सम्यक् विद्यालयस्य छात्रे आस्तम्। युवां, स्पष्टम्? एवं युवाम्। स्पष्टम् अनन्तरं सर्वे यूयं, यूयं पूर्वं विद्यालयस्य छात्राः आस्त, आस्त। एकवारं पुस्तकं पश्यन्तु सर्वे, दर्शयामि। दृश्यते वा? आम् पश्यन्तु, त्वम् आशीः। पश्यन्तु, आशीः, आस्तम्, आस्त। एकवचने आसीः, त्वम् आसीः, त्वं छात्रा आसीः, त्वं युवकः आसीः, त्वं युवती आसीः, त्वं बालिका आसीः, त्वं शिशु आसीः। युवां युवत्यौ आस्तां, युवां बाले आस्तां, युवां छात्रे आस्तां, युवां चतुरे आस्तां, युवां युवकौ आस्तां, युवां छात्रौ आस्ताम्। अनन्तरं यूयं, यूयं बालिकाः आस्त, यूयं छात्राः आस्त, यूयं नर्तक्यः आस्त, यूयं चतुराः आस्त, यूयं मूर्खाः आस्त। स्पष्टं खलु? महोदय किं कठिनम् अस्ति वा? न किञ्चित् अभ्यासः आवश्यकः। किञ्चित् सन्देहः अस्ति आं, मम वदतु, कः मनसि सन्देहः? वदतु। भवान् किञ्चित् पूर्वे अवदत् आसीत् आस्ताम् आसन् आसीत्, आस्ताम्, आसन्। आसन् अधुना युवं युवम् आसि त्वम् न आसीः, त्वम् आसीः युवां, युवम् आस्ताम् युवम् आस्त हम्म,
आसीत् किमर्थं प्रयोगं वदतु हाँ, आस्तम आसीत् आसीत् आसन् आसीदासन एकवचने बहुवचने पूर्वम एकवचने भूतकाले अच्छा भूतकाले आसीत् आसन् अहम बंगभाषया किंचित वदामि হ্যাঁ যেরকম ভাবে অস্তিস্তঃ সন্তি অসিস্থঃ স্থ অস্মি স্বঃ স্মঃ হুম রয়েছে না, হুম এটা বর্তমান কালে লট লকারের, ঠিক আছে। হুম হুম যখন আমরা ভূতকালে অতীতকালে ব্যবহার করব, উনি হুম ছিলেন, হ্যাঁ, হুম হুম আস্তি মানে কি আছে, রয়েছে, তাই না। হ্যাঁ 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 আর ছিলেন যখন প্রয়োগ করব তখন তো ভূতকালে প্রয়োগ করতে হবে, হ্যাঁ তখন তখন আসি। আছিত হ্যাঁ, হুম এবার তাদেরও আবার পুরুষ আছে। হুম প্রথম পুরুষে একবচন দ্বিবচন বহুবচন, আসিত আস্তাম আসন। হুম আচ্ছা আচ্ছা হুম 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 আছিত आसीत् আসত बालको आस्तं बालकाः आसन्। হুম উত্তর মধ্যম পুরুষে যেরকম ত্বম ইউয়াম ইউয়াম হয়, সেখানে যেরকম আমরা বলি ত্বম ছাত্রः আসি, হুম ইউয়াম ছাত্রः ছাত্রে ছাত্রौ স্থ, হুম ইউয়াম ছাত্রাः স্থ, হুম আমরা বলি সেরকম আসিহি ত্বম ছাত্রা আসিহি, হুম ইউয়াম ছাত্রে আস্তম, আস্তাম না, আস্তম, আস্তম আচ্ছা হুম ইউয়াম ছাত্রাः আস্ত। আচ্ছা হুম আর उत्तम पुरुषे अहम आसम, अहम छात्रः आसम, अहम बालः आसम, आबाम बालौ आस्व, वयं আচ্ছা बालौ बालाः आस्म। আচ্ছা শয়ব শয়মা যেরকম হয় হুম। ওখানে কোনো বিসর্গ নেই তাই তো না, ওখানে কোনো বিসর্গ নেই। আচ্ছা যেরকম তোমরা যদি লং লকার আমি আগে পড়িয়েছিলাম, তোমাদের মনে আছে কিনা জানি না, অপঠত অপঠতম অপঠন, হুম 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 अपठः अपठतम अपठत, হঠাৎ अपठम अपठाव अपठाम, পাঠাম হুম হুম সেখানে হুম কিন্তু আসব আসম। তাহলে এটার পুরো রূপটা হচ্ছে আসিত আস্তাম আসন আসিহি আস্তম আস্ত আসম আসবা আসমা হ্যাঁ, এই রূপটাই কণ্ঠস্থ করে নাও, কণ্ঠস্থ করে নিয়ে তারপরে ওইগুলো বসাও, বসিয়ে বাক্যটা অভ্যাস করো, তাও দেখবে সহজে তোমার মুখ থেকে ওটাই বেরোবে। হ্যাঁ अहम आसम, अहम पूर्वम पश्चिमबंगे आसम, হুম एवं अहम पूर्वम छात्रः आसम, अहम पूर्वम शिशुः आसम, अहम पूर्वम चतुरः आसम, अहम पूर्वम दरिद्रः आसम, अहम पूर्वम भिक्षुकः आसम, अहम पूर्वम স্থূলः आसम, अहम पूर्वम कृशः आसम। এরকম ভাবে আমরা বাক্য বলতে পারি। আবাম পূর্বম পশ্চিমবঙ্গে আসব, আবাম পূর্বম দেহল্যাম আসব, আবাম পূর্বম বালৌ আসব, আবাম পূর্বম চতুরৌ আসব। এবারে বয়ম, বয়ম পূর্বম বালকাः आस्म, বয়ম পূর্বম ছাত্রাः आस्म, বয়ম পূর্বম শিশवः आस्म, বয়ম পূর্বম চতুরাः आस्म, বয়ম পূর্বম। এইভাবে তোমরা প্র্যাকটিস করতে পারো না, করলে জিনিসগুলো হ্যাঁ বড় বড় হয়ে যাবে। ওই আসলে ওই ওই জায়গাটা একটুখানি কনফিউশন হচ্ছিল ওই আশিত আস্তামটার জায়গাটা এখন স্পষ্ট হয়ে গেছে অসুবিধা নেই আস্তু, এইটা পুরো প্রত্যেকের যেন মুখস্থ হয়ে যায় প্রথম কথা। আর যেইভাবে প্র্যাকটিস করতে বলেছি সেইভাবে তোমরা প্র্যাকটিস করো, দরকার পড়লে প্রত্যেকটা প্রথম পুরুষের একবচনে 10টা বাক্য লেখো, লিখলে দেখবো অনেক নতুন নতুন বাক্য আসবে। হ্যাঁ, প্রথম পুরুষে 10টা, দ্বিতীয় দ্বিবচনে 10টা, উত্তম বহুবচনে 10টা বাক্য, মধ্যম পুরুষেও সেরকম লেখো, উত্তম পুরুষেও লেখো, ঠিক আছে। লেখো, দেখো প্রথম পুরুষে যদি যেটা লিখবে সেটা একবচনে যেটা লিখবে সেটাকে দ্বিবচনে কনভার্ট করে দাও, সমস্যা নেই, আর নতুন করে ভাবতে হচ্ছে না। যদি স্যার আরেকটা নতুন করে যদি ভাবো তাহলে তোমাদের সুবিধা। যেরকম হুম, বালকः आसीत्, बालकौ आस्तां, बालकाः आसन्, ছাত্রः आसीत्, ছাত্রौ आस्तां, ছাত্রাः आसन्। হ্যাঁ, এইভাবে অঙ্কুরः आसीत्, অঙ্কুরौ आस्तां, অঙ্কুরাः आसन्। হ্যাঁ, পুষ্পম आसीत्, পুষ্পে आस्तां, पुष्पाणि आसन्। হ্যাঁ, এইভাবে বীজম आसीत्, বীজে आस्तां, বীজানি आसन्। হ্যাঁ, অনিন্দিতা বলো তো। বলছি যে তোয়াম দিয়ে আমরা যেটা বলছিলাম না তোয়াম অসিহি আসিহি,
আসিহি, হ্যাঁ। হুম। তো আমি ভবানের ক্ষেত্রে কি আসিহি হবে? না, না, ভবান আসিত। বলেছি আসিহি। না, মধ্যম পুরুষে শুধুমাত্র একটাই শব্দ হয়, ত্বম ত্বম। ইয়ম ইয়ম, ওটা ছাড়া আর কোনো শব্দ হবে না। উত্তম পুরুষে শুধুমাত্র একটাই শব্দ হয়, অহম আবাম বয়ম। ওই দুটো শব্দ দুই মধ্যম পুরুষ আর উত্তম পুরুষের জায়গায় একদম ধরা মাথা, ওদের দুজনকে সরানো যাবে না। বাদ বাকি যত শব্দ আছে সব প্রথম পুরুষে। হুম, বুঝে গেল? হ্যাঁ, বুঝেছি। হুম। ওই দুটো আর শব্দ ফিক্সড। হ্যাঁ, হ্যাঁ, আর ওটার ওই প্রথম পুরুষের এটা বহু বচন হচ্ছে আসন, মানে অহম আসন। আর না, আহ, কেন হবে? আসাম, আসাম, অহম অহম আছে। আসাম। হ্যাঁ, হুম, মকার আসাম, ঠিক হ্যাঁ, আছে। আর এটা হলে সেক্ষেত্রে হবে আসন হবে হচ্ছে কিসের বহু বচনে? প্রথম পুরুষের বহুবচন। প্রথম পুরুষের বহু বচনে বচনে আসন মানে ন হবে। আর উত্তম পুরুষের এক বচনে আসাম মানে ম হবে। अहम आसम, अहम आसम, অহম अहम আসাম। फलानी पुष्पानी आसन, फलानी पुष्पानी आसन, फलानी पुष्पानी आसन। হুম। ঠিক, ফলানি পুষ্পানি আসাম। হুম, হুম। শুধু ওইটা মুখস্থ করে না, মানে একই, মানে কনসেপ্টটা কিন্তু একই। অস্তিস্তহ সন্তি অস্তিস্তহ স্থা অস্মি স্বাহা স্মাহ। এটা আমরা পড়েছি, জানি প্রত্যেকে। হুম, হুম। হুম। তারপরে আসিদ আস্তাম আসন, আসিহি আস্তাম আস্তা, আসম আসবা আসমা। ব্যাস, এটাকে মুখস্থ করে নাও। তারপরে ক্রিয়াপদ, এই কর্তাপদ লাগাও, কর্তৃপদ লাগিয়ে অভ্যাস করো। बालकः आसीत् बालको आस्तं बालकाः आसन् त्वम् असिहि त्वं बालकः आसिहि त्वं बालको आस्तां सम्मतं युवां बालको आस्तं यूयं बालकाः आस्त अहं बालकः अस्मि आसम् आवां बालकौ आस्व वयं बालकाः आस्म। যতক্ষণ না সরবরাহ হচ্ছে ততক্ষণ প্র্যাকটিস করো। হুম। তারপর দেখবে তোমরা নিজেরাই বাক্য বলতে পারবে। अस्तु। अस्तु महोदय। इतोपि कस्यचित् संशयः? এরপরও মানে কারোর সংশয় আছে এই বিষয়টায়? ব্রজদীপ, পাম্মি, সুমনা, ধৃতি, মেঘদীপা, ভাস্বতী। সংশয়ः अस्ति वा? महोदय। नास्ति महोदय। नास्ति खलु? मेघदीपे संशयः अस्ति किम्? नास्ति। अस्तु। वृतति, प्रश्नः, संशयः, जिज्ञासा? नास्ति। नास्ति। अस्तु। अनन्तरम् अहं प्रक्षामि। धृति, प्रश्नः? अधुना नास्ति। अस्तु, अधुना नास्ति। पूर्वमासीत् वा? अस्तु, भवतु। तर्हि सर्वेभ्यः पुनः तर्हि महोदय, वदतु। একটা কথা ছিল, জিজ্ঞাসা করছিলাম যে আমাদের ক্লাস কতদিন পর্যন্ত তাও চলবে? তোমরা যদি বলো, ঠিক আছে, আমি কালকেরই শেষ করে দেবো তোমাদের। না, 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 সেটা না, ওই জন্য বলছি না। ওই আগের দিন ডিএম স্যারের ক্লাসে কথা হচ্ছিল, তো উনি সেখানে মানে বলছিলেন আর কি যে ডিসেম্বরে তো শেষ হওয়ার কথা ছিল। এবার আমরা তখন বলেছি যে এরকম যেহেতু আমরাই আমাদের পরীক্ষার জন্য বন্ধ রেখেছিলাম ক্লাসটা আপনাকে বলে, তো ডিসেম্বরটা হয়নি, জানুয়ারি থেকে তারপর স্টার্ট হয়েছে, সেই জন্য উনিও জিজ্ঞাসা করছিলেন এটা আর কি, সেই জন্যই বললাম আর। বিষয় হচ্ছে এই বইটা আমি শেষ করে তোমাদের ক্লাস শেষ করব, ঠিক আছে? এটা আমার চিন্তা ভাবনা রয়েছে। কেননা তোমাদের আপাতত যতটুকু হয়েছে, ঠিক আছে, সেটা যথার্থ নয়। বইটা শেষ হলে পরে মোটামুটি তোমাদের একটা চলে আসবে। আর এখন যে মোটামুটি যে চর্চাগুলো আমরা করছি, ঠিক আছে, সেটা বইটাই আধার করে আমরা চর্চাটা করছি, ঠিক আছে? এবং তোমাদের আশা করি তোমাদের অনেকটাই উন্নতি হচ্ছে, উপকার হচ্ছে, হ্যাঁ, একদম করতে পারছো। তো এইটা বইটা শেষ করেই হয়ে যাবে। দেখো, এবারে আমাদের কি হয়, এই অনলাইনে তো ওইভাবে ক্লাস তাড়াহুড়ো করে পড়িয়ে দেওয়ার ব্যাপার থাকলে কি বলতো, শুধু সিলেবাস শেষ হবে, আলটিমেটলি তোমাদের কিছু হবে না, ঠিক আছে? তাই না বলেই আমি তোমাদের ধীর গতিতে যতটা পারি পড়ানোর চেষ্টা করছি। আর মাঝখানে আমি আবার প্রথম থেকে শুরু করেছি, এটাও তোমরা জানো। কারণ মাঝখানে করেছে অনেক জিনিস, অনাভ্যাসের কারণে কি হয়, আমরা ভুলে যাই। কারণের কারণে আমাদেরকে রিমাইন্ড করাতে আবার সময় লেগেছে। তাহলে এইগুলো তো তোমাদের কাছে জল ভাত ছিল, সেই জিনিসগুলো একই জিনিস যখন রিমাইন্ড করাচ্ছি তোমাদের মনে নেই, তোমাদেরকে আবার মনে করতে হচ্ছে নতুন করে। তখন ভাবলাম কি না, অনাভ্যাসের কারণে তোমরা জিনিসগুলো ভুলে গেছিলাম।
তো যাই হোক, তো বইটা শেষ করে আমরা করবো, আমরা চেষ্টা করবো এই বইটা শেষ করবো, ঠিক আছে? দেখো হুম। আমাদের বইটিতে